श्रीसूक्तम् ॐ श्रीगुरुभ्यो नमः हरिः ॐ ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहा ताम आवह जातवेदो लक्ष्मीं मणपगामिनी यस्याम् इरण्यं विन्देयं कामस्वं स्वं पुरुषाणहम् अश्वपूर्वारतमध्याम् अश्विनादप्रभोधिने श्रियं देवीमुपक्वये श्रीमादेवी सतां कां सोऽस्मितां हिरण्यप्राकारामाद्राञ्ज्वलन्तीं तृप्तान् तर्पयन्तीम् पद्मेऽस्थितां पद्मवर्णान्तामिहोमक्वये श्रियं चन्द्रां प्रभासा यशसाञ्ज्वलन्तीं श्रिया लोके जेवतुष्टामुदारां तां पत्मिनीमीं शरणमहं प्रबध्ये लक्ष्मीर्नाशयां ग्रान्कृते आदित्यवर्णे तपसोऽतिजातो वनस्पतयस्त्वपवृक्षो च तस्य पलानि तपसानुजान्तु मायाश्च रायाश्च भाग्याः लक्ष्मीः उपैतु मान्देवसह कीर्तिश्च मनुनासः प्रादुर्भूतोऽस्मिराश्चेस्मिन्कीर्तिमिर्दिं दधातु मे क्षुप्पासामलाञ्ज्येष्टाल्लक्ष्मीन्नासयाम्यहम् अभूतिमसवृद्धिं च सर्वानुगृहे गृहात् गन्धद्वारान्दुरान्दर्शान् नित्यपुष्टां करीषिणे एम् ईश्वरीयं सर्वभूतानान्तामिहोपक्वये श्रियं मनसः काममाहूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यश्च मासीति तयसामृशः प्रजाभूता मयि श्रियं वासय मे कुले मातरं पद्ममालिनीं आपसृगन्धृदानि हलीत मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहा ध्रा यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां लक्ष्मीं जातवेतो महावहा ताम जातवेतो लक्ष्मीं मासया गृहान् यस्यां हिरण्यं प्रभूतं गावोऽस्वान् विन्देयं पुरुषानहं महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीप्रचोदयात् श्रीवत्सस्वमायुस्यवारो ओज्ञमावि दाक्षोभामानं महीयते ए्यं धनं पशुं बहुपत्रलाभं वस्त्रं दीर्घमायुः ॐ शान्तिः शान्ति शान्ति हरिः ओम्